चिद्वार संपादनस्य पूर्वसिद्धतया तु जाता खले वाली यूपो भवति इत्यत्र यूपस्य यूपस्य छेदन तक्षण उश्रयाणां निवृत्तिः द्वार संपादन शक्त्या प्राशित क्रीडा भक्षणार्थेषु कृष्णलेषु अविधारणजन्योपकारस्य स्वादिमन संपादयितुम् अशक्यत्वात् अविधारणात् निवृत्तिः तत्र संपादन संपादना शक्त्या किं संपादना शक्त्या निवृत्तिः बाधा तो कृष्णलानां धान्यविशेषाणाम् इडा भक्षणार्थे यदि धान्य कृष्णलेषु अभिधारणजन्य उपकारः यत्र क्रियते तत्र स्वादिमन सम्पादयितुम् अशक्यत्वात् कृष्णानाम् अभिधारणे कृष्णलानां कृष्णलेषु स्वादत्वं तत्र आधातुं न शक्यते तो तत्र असम्भवात् द्वार संपादना शक्त्या निवृत्तिः तत्र स्वादिमन सम्पादनस्य निवृत्तिः भवति द्वार संपादनस्य अशक्त्या कृष्णलेषु अभिधारणजन्योपकारकस्य अपकारस्य स्वादिमन संपादितुम् अशक् क्वचित् सिद्धशेषि विरोधात् निवृत्तिः सिद्ध पुस्तकः नास्ति भवतां पुरतः अस्ति अस्ति स्वामिनः। यथा आग्रयण दक्षिणादिरूपे वत्से अन्वाहार्य धर्मस्य पाकस्य सिद्धशेषि विरोधात् यत् सिद्धं तस्य शेषी शेषित्वात् शेषित्वेन यद्विरोधः समायाति तस्मात् निवृत्तिः अर्थात तेन बाधः भवति जी बाकी ही कृते वत्सो नश्येत तन्मांसमेव दक्षिणा दत्यात् क्वचित् साध्य शेषि विरोधात् निवृत्ति अत्र सिद्ध शेषि विरोधात् निवृत्ति यदि सिद्धं दक्षिणा वत्सः दक्षिणायाम् आग्रहण दक्षिणादिरूपे वत्से वत्सा दीयते यदि पाके यावत् तस्य अन्वाहार्य धर्मस्य पाकस्य पाके यदि पाके ही कृते सति वत्सो नश्येत म्रियते तर्हि तस्य मांसम् एव दक्षिणां दद्यात् अस्य को अभिप्रायः स्वामिनः? वत्सः नाम किम्? वत्सः आग्रायणादिषु दक्षिणा वत्सः दक्षिणायां दीयते दक्षिणा ऋत्विभ्यः तो यदि पाकात् अस्मात् अंतराले दक्षिणः दक्षिणायां दक्षिणार्धं यः वत्सः आनीतः सम्रियेत् चेत् तो तस्य तर्हि किं दद्यात् मांसमेव दक्षिणारूपेण दद्यात् अर्थात् अपरः वत्सः न देयः न देयः तस्य मांसस्य का तत्र तद् भविष्यति किन्तु अत्र बाधः किं भवति इत्यस्य विचारः यथा शेषविरोधात् निवृत्तिः शेषि शेषिविरोधात् निवृत्तिः तत्र वत्स दक्षिणायाः दक्षिणार्धं यः वत्सः आनीतः सः पाके कृते यदि म्रियेत् चेत् तस्य मांसमेव दक्षिणां दद्यात् ये शेषविरोधात् निवृत्तिः अत्र अस्य उदाहरणं दत्तं क्वचित् साध्य शेषिविरोधात् निवृत्तिः साध्यशेषिविरोधात् निवृत्तिः पूर्वं किम् आसीत् शेषी विरोधात् निवृत्तिः साध्य सिद्धशेषि विरोधात् निवृत्तिः इदानीं साध्यशेषि विरोधात् निवृत्तिः यदा वार्हस्पत्यो नैवारः सप्तदश शरावश्चरुर्भवति अत्र निर्वाप्येषु व्रीहिषु चतुरो मुष्टि निर्वपति इत्यादि इति अतिदेशप्राप्तस्य चतुर्मुष्टिपरिमाणस्य व्रीहिसाध्यस्य सप्तदश शराव परिमाण परिमाणचरुरूपसाध्यशेष विरोधित्वात् संख्यामुष्ट्योर् अन्यतरस्य बाध्यत्वसंभवे जघन्यत्वात् मुष्टेर्निवृत्तिः वार्हस्पत्य यज्ञे वार्हस्पत्यो
नैवारः सप्तदशशरावश्चरुर्भवति। सप्तशरावः नाम कश्चित् ये कुल्हड़ सदृशं कश्चित् ये पात्रविशेषः, तो सप्तदश पात्र परिमितं तस्य तावत् निवारेभ्यः चरुर्निर्मीयते। निर्वाप्येषु व्रीहिषु चतुरोमुष्टिर्निर्वप्यति इति अतिदेशप्राप्तस्य। तत्र अन्यत् किं वर्तते? निर्वाप्येषु व्रीहिषु चतुरोमुष्टिर्निर्वपति। चतुर्मुष्टिपरिमितं मुष्टि इति परिमाणविशेषः। निर्वपति अतिदेशप्राप्तस्य चतुर्मुष्टिपरिमाणस्य व्रीहिसाध्यस्य सप्तदश शराव परिमाण चतुरूपसाध्य शेषि विरोधत्वात्। अब एकस्मिन् अत्र विधि वर्तते अष्टौ सप्तदश शरावः निवाराणां सप्तदश शरावः। अन्यत्र वर्ते चतुरो मुष्टिः व्रीहिषु चतुर्मुष्टिः। तो येषां तत्र किं भवति? बाध्यबाधकत्वं भवति। चतुर्मुष्टिपरिमाणस्य व्रीहिसाध्यस्य सप्तदश शराव परिमाणचरुरूप साध्यशेषि विरोधित्वात् संख्यां मुष्ट्योः अन्यतरस्य बाध्यत्वासंभवे। बाध्यत्व बाधावश्यं भावे। यदि चतुरो मुष्टिः व्रीहिपक्षे चतुरो मुष्टिः स्वीक्रियेत चेत् तर्हि नैवाराणां सप्तदशमुष्टीनां बाधः भवति। यदि नैवाराणां सप्तदशमुष्टीनां स्वीकारः क्रियते चेत् तर्हि व्रीहीणाम् अष्टौ कति सन्ति? चतुरो मुष्टिः इत्यस्य बाधः भवति। तो एवं जघन्यत्वात् मुष्टेर्निवृत्तिः। शेष विरोधात् निवृत्ति। तो अत्र जघन्यं किं? जघन्यपक्षः किं? ओ मुनिजी, जी स्वामी। जघन्यपक्षः चतुरो मुष्टि व्रीहीणां व्रीहिषु चतुरो मुष्टिः इत्यस्य जघन्यत्वम्। सप्तदशशराव नैवाराणां सप्तदशशराव इत्यस्य उत्तमपक्षत्वात् जघन्यपक्षस्य चतुरो मुष्टि व्रीहीणां चतुरो मुष्टिः इत्यस्य निवृत्तिर्भवति। तो एवं विधा बाधाः भवति तस्य शेषी विरोधस्य। सिद्धशेषि विरोधात् निवृत्तिः। न सिद्धशेषि विरोधात् तो मांसपक्षे आसीत्, तस्य वत्सधरपक्षे द्वितीयः सिद्धशेषि विरोधात् निवृत्तिः। सिद्धशेषि विरोधात् निवृत्तिः इत्यस्य उदाहरणं स्पष्टं जातम्। जी समीचीनम्। अच्छा, यथा क्वचित् साध्यशेषि विरोधात् निवृत्तिः। अग्रे ये द्वारलोपान् निवृत्तिः इत्यस्य उदाहरणानि सन्ति। साध्यशेषि विरोधात् निवृत्ति यथा भारसपत्यो नैवार सप्तदशशराव चरुर्भवति इत्यत्र निर्वाप्येषु व्रीहिषु द्विजातम्। अच्छा, क्वचित् विरोधाभावेपि प्रयोजनाभावात् निवृत्तिः। तत्र विरोधे असति अपि। यथा आगायणादिदक्षिणारूपे वाससि पाकस्य प्रकृतौ हि अन्वाहार्यरूपदक्षिणा द्रव्यनिष्पत्त्यर्थं दक्षिणागनौ अपरिमितं महान्तमोदनं पचति इति पाको विहितः। आग्रयणे दक्षिणारूपे वाससि पाकस्य वाससि वस्त्रेव वस्त्रादिषु पाकः प्रकृतौ अन्वाहार्यरूपदक्षिणाद्रव्यनिष्पत्त्यर्थम्। अच्छा, क्वचित् विरोधा प्रयोजनाभावा निवृत्तिः प्रकृतौ अन्वाहार्यरूपदक्षिणाद्रव्यनिष्पत्त्यर्थं दक्षिणाग्नौ परिमितं
महान्तमोदनं पचति। ये दक्षिणाग्नौ अपरिमितं महान्तं ओदनं बहु मानम् ओदनं पचति। महान्तं ओदनं पचति इति पाको विहितः। अब इह दक्षिणाद्रव्ये वाससि प्रागेव निष्पन्ने, दक्षिणाद्रव्ये वाससि प्रागेव निष्पन्ने स्थिते तन्निष्पत्ति अनुपयोगिना किं पाकेन। क्या हो जाए? जी। वाससि पाकस्य दक्षिणारूपे वाससि पाकस्य हन्तम् ओदनं पचेति तन्निर्विरोधः नास्ति। तन्निष्पत्त्यनुपयोगिना किं पाकेन न प्रयोजनाभावात् निवृत्ति। अत्र प्रयोजनाभावात् निवृत्ति इत्यस्य उदाहरणं दीयते। द्वारलोपात् निवृत्तिरित्यत्र द्वारशब्देन यद्वार द्वारतया फलतया वा प्रयोजनं विवक्षितफलानां मृतस्य प्रयोजनं तत्सर्वं विवक्षितम्। तो दक्षिणाद्रव्ये वाससि प्रागेव निष्पन्ने स्थिते तन्निष्पत्ति अनुपयोगिना पाकेन किम्। पाकस्य प्रयोजनं नास्ति, अतएव निष्प्रयोजनत्वात् किं भवति? निवृत्तिः। निवृत्तिः नाम बाधः। द्वारलोपानिवृत्तिरित्यत्र द्वारशब्देन यद्वारतया फलतया वा प्रयोजनं तत्सर्वं विवक्षितम्। पुरा पृष्टं भवता। द्वारः किम्? द्वारः भवति यद्वारतया अर्थात् यद्वारेण यद्फलतया वा प्रयोजनं तत्सर्वं विवक्षितम्। अर्थात द्वारशब्देन केवलं यस्य द्वारेण इति तत्र तृतीया भवति द्वारतया यद्द्वारेण फलतया च यद् विवक्षितं तत्सर्वं द्वारलोपः इति अस्मिन् पदे द्वार इति पदेन फलम् अपि भवति, द्वारः अपि भवति, क्रिया अपि। तेन मृदे यजमाने क्रियमाणायाम् इष्टौ आयुराशास्त इत्यादि मंत्राणां विवक्षितफलानां मृदस्य यजमानस्य आयुरादिफलरूपान् निवृत्तिरपि उदाहरणम् इत्यादि द्रष्टव्यम्। अत्र यदि द्वारलोपेन केवलं तत्र द्वारतया और फलतया द्विविधं भवति। द्वारतयापि भवति फलतयापि भवति। द्वारलोपेन यद्भवति तस्य उदाहरणानि और फलरूपेण यदुदाहरणानि भवन्ति तदग्रे मृतस्य यजमानस्य आयुरादिफललोपात् निवृत्तिः इत्यस्य उदाहरणम्। तो क्वचित् प्रत्याम्नानात् प्राकृतपदार्थनिवृत्तिः सापि अनेकविधा। इदानीं निवृत्तिः द्वारलोपात् निवृत्तिः अस्माभिरधिगता। प्राकृतपदार्थनिवृत्तिः अग्रे वक्ष्यति। सा प्राकृतपदार्थनिवृत्तिः अनेकविधा। क्वचिद् उपदिष्टपदार्थविरोधात् तन्निवृत्तिः। उपदिष्टेन पदार्थेन यद्विरोधः समायाति तेन पदार्थ प्राकृतपदार्थनिवृत्तिः। औदुम्बरो यूपो भवति। वैकृत पशाऊ अतिदेशप्राप्तयूपोद्देशेन औदुम्बररूप प्रकृति द्रव्यविधानात् उदुम्बर प्रकृति के यूपे प्राकृतस्य बिल्बपलाशादि विरोधेन प्रकृतित्वासंभवात् निवृत्तिः। एवं भवति प्राकृतपदार्थ निवृत्तिः। अच्छा जी, शिवम मणि गतः। शिवम मणि निर्गतः। ओ भवि जी, भविवत् जी स्वामी चरण क्वचित् नेट बाधा वर्तते। अच्छा अच्छा। क्वचित् उपदिष्टपदार्थगतश्रुतनैरपेक्षश्रुतौ विरोधात् निवृत्ति। इदानीं प्राकृतपदार्थनिवृत्तिः। प्राकृतपदार्थनिवृत्तिः बहुविधा भवति। उपदिष्टपदार्थगतश्रुतनैरपेक्षश्रुतौ विरोधात् निवृत्तिः। यथा नैवारश्चरुर्भवति इत्यत्र निवारपृथिके चरौ व्रह्यतण्डुलानामपि मिश्रणेन
प्रकृतित्वसंभवेऽपि निवारशब्दपरतद्धितो उत्पत्ति अवगतनैरपेक्षविरोधात् व्रीहीणां निवृत्तिः नैवारश्चरुर्भवति। अत्र निवारपीडिके चरौ यदि तस्मिन् निवारे चरुः तस्मिन् व्रीहि इत्यादीनामपि मिश्रणं स्यात् चेत् तर्हि किं भविष्यति? तेन प्रकृतितत्त्वसम्भवे सति अपि प्रकृतितत्त्वसम्भवे सम्बन्धे सति अपि सम्भवेऽपि निवारशब्द परत पर निवारशब्द पर तद्धितोत्पत्त्यवगतेन ये नैवारः इति तद्धितं वर्तते। रामस्वामी जी स्वामी पद निवार तद्धितम स्यात् मैं तद्धिता स्वामी जी संपदा तद्धितमेव नैवारपदे निवारशब्दपरतद्धितः नैवारः तद्धितोत्पत्ति अवगत नैरपेक्ष विरोधात् व्रीहीणां निवृत्तिः नैवाराणां व्रीहि सापेक्षाणां चरुप्रकृतित्वे हि सापेक्षम् असमर्थम् इति असामर्थ्यात् तद्धितोत्पत्तिर्न स्यात्। यदि नैवारा व्रीहि सापेक्षाः और येषां चरु इत्यस्मिन् नैवारश्चरुर्भवति इति व्रैहितण्डुलानामपि तत्र मिश्रणं स्यात् चेत् तर्हि तत्र नैवार इति पदस्य साक्षेप समर्थम इति सामर्थ्यात् तद्धितोत्पत्तिर्न स्यात्। तर्हि तु निवार एव भवितव्यम्। निवार व्रीहि तण्डुलानां निवारश्चरुर्भवति निवार व्रीहि तण्डुलानां चरुर्भवति नैवाराणां व्रीहि सापेक्षाणां चरुप्रकृतिके सापेक्षम् असमर्थम् इति असामर्थ्य तद्धितोत्पत्तिरेव न स्यात्। क्वचिद् अविरोधेनापि नैरपेक्षात् निवृत्तिः विरोधादपि निवृत्तिः और नैरपेक्षेण तत्र नैरपेक्षादपि निवृत्तिः। यथा ग्रयणे वासो दक्षिणा वत्सः प्रथमजो दक्षिणा इति श्रुताभ्यां वासो वत्साभ्यां ऋत्विजाम् आनदौ तयोर अन्वाहार्य निरपेक्ष कारणत्वात् प्राकृतान्वाहार्यादिक्षणा निवृत्तिः। आग्रहणे दक्षिणा वत्सः प्रथमजो दक्षिणा प्रथमः जातः गवां प्रथमः जातः वत्सः दक्षिणा श्रुताभ्यां वासो वत्साभ्यां ऋत्विजाम् आनतौ तयोर अन्वाहार्य निरपेक्ष कारणत्वात् प्राकृतौ अन्वाहार्य दक्षिणाया निवृत्तिः। क्वचित् नैरपेक्षाभावेऽपि नियमवशात् निवृत्तिः क्वचित् विरोधात् निवृत्तिः क्वचित् विरोधे असति अपि निवृत्तिः अविरोधादपि निवृत्तिः क्वचित् नियमवशात् निवृत्तिः। यथा ऋतपेये औदुम्बरः सोमचमसो दक्षिणा सा प्रियाय सगोत्राय ब्रह्मणे देया। यथा ऋतपेये औदुम्बरः सोमचमसो दक्षिणा औदुम्बर निमित्तं सोमचमसः कश्चित् सोम इति सोमचमसः चमसः पात्रविशेषः तं पात्रं दक्षिणां दत्यात्। तो तद्दक्षिणा सप्रियाय सगोत्राय ब्रह्मणे देया इति श्रुतेन सोमचमसेन केवलं ब्रह्मणे दत्तेन लौकिकोपायान्तरम् अनपेक्ष ये सोमपायः केवलं ब्रह्मणे दद्यात् ऋत्विग्भ्यः दक्षिणां ब्रह्मणे देया इति मात्रं स्यात् चेत् तर्हि नास्ति बहुविस्तरः। किन्तु यत्र सगोत्राय दक्षिणा सप्रियाय सगोत्राय ब्रह्मणे देया इत्यादि श्रुतेन सोमचमसेन केवलं ब्रह्मणे दत्तेन लौकिकोपायान्तरमनपेक्ष ऋत्विजाम् आनतेरसम्भवेऽपि श्रुतनियमसविधिः वशात् प्राकृत्या 12 शतदक्षिणायाः
निवृत्तिः। प्राकृत्या अस्मिन् प्राकृत्या द्वादश शत दक्षिणायाः निवृत्तिः इत्यादि उदाहरणीयम्। तस्य नियमवशात् निवृत्तिः, नियमवशात् यद् निवृत्तिर्भवति तस्मिन् अस्य प्राकृते औदुम्बर सोमचमसौ दक्षिणा सप्रियाय सगोत्राय ब्रह्मणे देया इत्यत्र नियमवशात् अन्येषां निवृत्तिः। प्रतिषेधशब्देन यः कश्चित् प्राकृतपदार्थात् निवृत्तिफलको विधिः स सर्वोऽपि विवक्षितः। तत्र प्रतिषेधः यत् प्रोक्तं निवृत्तिः प्रतिषेधः एव भवति, बाधा एव भवति। प्रतिषेधशब्देन अत्र यः कश्चित् प्राकृतपदार्थ निवृत्तिफलको विधिः स सर्वोऽपि विवक्षितः। तेन महापितृयज्ञे नार्षेयं वृणीत इत्यनेन आर्षेय करोति, आर्षेय वर्णवर्जी प्रकृतिवत् कुर्यात् इति पर्युदासेन या तस्मिन् आर्षेय वर्णनिवृत्तिः यां च नतौ पशौ करोति इति निषेधाद्या पाशवाज्यभागात् निवृत्तिः भागनिवृत्तिः आज्यभागौ यजति इति अपूर्वता अपूर्वता परविधिना आज्यभाग व्यतिरिक्तांगानां निवृत्तिः सा सर्वत्रापि उदाहरणम्। प्रतिषेधात् प्राकृत पदार्थ निवृत्ति, तो प्राकृत पदार्थ निवृत्ति महापितृयज्ञे नार्षेयं वृणीत, नार्षेय नार्षेय वार्षेय आर्षेय वर्णस्य निषेधात् प्राकृत पदार्थस्य निवृत्तिर्भवति। शोभनं शिवमणि नैव आगतः, भैरव निर्गतः। अत्रैव अस्मि स्वामीचरणः। अच्छा, ये वाह। तो प्राकृत निवृत्तयः कतिविधाः सन्ति इत्यस्य मीमांसा जाता। जी। अत्र एवं च दर्शपूर्णमासयोः कपालेषु श्रवयतीति वाक्यस्य तण्डुलहविष्केषु चित्रादिषु व्रीह्युपादाननिवृत्तेरेव फलत्वात्। सापि अत्र उदाहरणं। यथा च कपालेषु श्रवयति इति विधेः तण्डुलहविष्कासु विकृतिषु प्रकृतिद्रव्योपादाननिवृत्तिरेव फलं, तथा प्रपञ्चेन प्रसाधितम् अस्माभिः विधिरसायन नाम कश्चित् ग्रन्थः भविष्यति। क्यों जी? एवं प्रदीयते विधिरसायनं नाम कश्चित् ग्रन्थः भविष्यति। तस्मिन् विधिरसायने अनेन मीमांसाया अस्ति सम्प्रदाय। तस्मिन् विधीनां निषेधानां महता विस्तरेण अनेन प्रतिपादितम्। एवं उपदेश विषये अतिदेश विषये च पृथक् निरूपणीयेषु निरूपितेषु तदुभय साधारणयोः तंत्र प्रसंगयोः निरूपणीययोः एकादशे तंत्रे निरूपितम्। एकादशे तंत्रे निरूपणम् अतिदेश विषये पृथक् निरूपणीयेषु निरूपितेषु तदुभय साधारणयोः तंत्र प्रसंगयोः निरूपणम् एकादशे तंत्रे तत्त्रिविधम्। पठितुं शक्यते मणिजी? जी स्वामीचरणम्। तत्त्रिविधम् फलतन्त्रं पदार्थतन्त्रम् अनुष्ठानतन्त्रम् इति। जी। तत्र दर्शपूर्णमासाभ्यां सर्वकामो यजित इत्यत्र फलम् उद्दिश्यो
उपादीयमानानाम् अग्नेयादीनां षण्णां द्वन्द्वावगतं राजसूयेन स्वराज्यकामो यजेत इत्यत्र बहूनाम् इष्टिपशुषु नामकेन नाम्ना तन्त्राभिधानावगतं च साहित्यं विवक्षितम् इति सहितानां फलान्वयात् अग्नेयादीनां षण्णां फलं राजसूयानां गृहीतयागानां च फलं साधारणं तदेतत् फलतन्त्रम्। पवनं त्रिविधं तंत्रेषु फलतंत्रं पदार्थतंत्रम अनुष्ठानतंत्रम तत् फलतंत्रम मीमांसितम्। जी अग्रे पठामि स्वामिचरण। हाँ हाँ, पदार्थतंत्र। जी तदेतत् फलतं समे दर्शपूर्णमासाभ्यां यजेत पौर्णमास्यां पौर्णमास्यां यजेत दर्शपूर्णमासयोः चत्वार ऋत्विज इति विहिता देशकालकर्तारः एकफलसाधनानां कर्मणां यथा योगं साधारणा इति एतत् पदार्थतन्त्रम्। पदार्थतन्त्रम् एकफलाम् द्वितीयं एक अनुष्ठानं, जी स्वामिचरण तृतीयम् एक अनुष्ठानं। फलानां जी स्वामिचरण मम ध्वनि आयाति स्वामिचरण। हाँ हाँ। जी एक फलानाम एक देश कालकर्तृकाणां यदंगभूतप्रयाजाद्यनुष्ठानं साधारणं तद अनुष्ठानतन्त्रम्। यत्र तु फलैक्येऽपि देशकालकर्तॄणाम् अन्यतमस्यापि भेदः तत्र प्रतिप्रधानम् अंगानुष्ठानावृत्तिलक्षण आवापः। वाह वाह। तत्र द्वादशाहे द्वादशानां सोमयागानां द्वादशसु द्वादशसु अहसु द्वादश दिनेषु जी अहसु कर्तव्यानां कर्तव्या कालभेदात् श्रुत्या कालकर्तव्य सवनीय पशु प्रभृत्यंगाना अंगानुष्ठानवृत्तिः वरुणप्रघासेषु नवहविषु अकायाम् इष्टौ विहारद्वयं विधाया विधायाष्ट अध्वर्युर्विहारे हविरप्यासादयति मारुतिमेव प्रतिप्रस्थाप। अवींषि आसादयते। एवं भवति अस्य पाठः। जी समीचीनं। वर्णप्रकाशेषु नवहविष्कायाम् इष्टौ विहारद्वयं विधाय अष्टौ अध्वर्युर्विहारे हवींषि आसादयति मारुतिम् एव प्रतिप्रस्थाता दक्षिणस्मिन् इति जी अस्मिन्निति एवं अस्य पाठः। दशभेद विधानात् विधानात् तत्र तत्र दशेष्टानां हविषां मारुत्याश्च अंगानुष्ठानं भिद्यत इति तत्र तत्र देशे अष्टानां हविष्टानां दशविधानं भवति। उपरि यतः हविषां स्थितिर्न भवति मरुत्याश्चङ्गानुष्ठानं भिद्यत इति देशभेदेन तदा वृत्तिः। जी तदैव गार्हपत्ये पत्नी संज्ञाजान् जुहोति इति विहितानाम् आपराग्निहोमानां देशकालैक्ये अपि अध्वर्यो प्रस्थातृरूप कर्तृभेदाद् भेदः। अध्वर्यो अग्रे किं वर्तते? अध्वर्यो प्रस्थाता, अध्वर्यो प्रतिप्रस्थात्री, अध्वर्यो जी प्रतिप्रस्थात्य भेदात्। आत्मीरूप कर्तृभेदात् भेदः। यत्र कर्तृत्वाधिष्ठानभेदेपि कर्तृकारकभेदः तत्रापि प्रयोगभेदेन अंगानुष्ठानावृत्तिरेव। यथा अग्नौ वैष्णवम् एकादशकपालं निर्वपति वामनो दक्षिणा सोमापौष्णं चरुं निर्वपति श्यामो दक्षिणा इत्यादि वाक्यविहितेषु राजसूयान्तर्गतयागेषु देशकालफलभेदाप्रतीतौ अपि वामनानतर किम् अस्ति स्वामिचरण? वामनानतैरग्नौ वैष्णवयागः कर्तव्यः। जी वामन आनकैः
वामनेन तत्र वामनाः ये भवन्ति किं नाम ये द्वारस् इति देशभाषायां बौनिया जी यत् तत्र पूर्वे बौनिया इति कथ्यते बौना पौन सावना वामन आनदैः राजसूये राजसूय अंतर्गते एकः देशकालभेदा प्रतीतौ अपि वामनेन आनीतेन आनतेन अग्निना तत्र वामनः तम् अग्निम् आनयति वामनानतैर् अग्नौ वैष्णवयागः कर्तव्यः श्यामानतैर् औष्णश्चरुः इति श्यामानते कृष्णवर्णेन यदि कृष्णवर्णेन ये कलवा इति नाम से तेभ्यः यदि अग्निः आनीयते तेभ्यः किं क्रियते सोमा सोमा सोमाप सोमाप पौष्ण सोमा पौष्णचरुः कर्तव्यः इत्येवं दक्षिणाव्यवस्थायां तद्भेदात् कर्तृकं भिद्यत इति ततः प्रतियागं प्रयोगभेदात् अंगानुष्ठाना वृत्तिः यो पूर्वं किं प्रोक्तं प्रयोगभेदात् प्रयोगभेदेन अंगानुष्ठान आवृत्तिरेव रोगनम् जी यानि कालभेदेन कर्तव्यानाम् अपि प्रधानानाम् एककपालानि अङ्गानि तानि गृह्यमाण विशेषात् विशेषत्वात् सर्वेषां तन्त्रं भवन्ति अनुष्ठानतन्त्रम् इदानीम् अस्माभिः मीमांस्यते फलतन्त्रम् अधीतम् अस्य अनन्तरं किम् आसीत् फलतन्त्रानन्तरं पदार्थतन्त्रम् इदानीम् अनुष्ठानतन्त्रम् यथा ज्योतिष्ठोहैर अग्निशोमीय अनुबन्ध्य पशूनां दीक्षासु यूपं छिन्नत्ति इति दीक्षाकालकर्तव्यत्वेन विहितो यूपः यथा यथा वा द्वादशाहे द्वादशानां सोमयागानाम् अहर्भेदेन कर्तव्यानां दीक्षोपषदादय इति एवं रूपेण सापवादं तन्त्रम् एकादशे निरूपितम् द्वादशे प्रसंगो निरूपितः एकादशो अन्यस्य सापवादः जी अच्छा एकादशेऽध्याये किं निरूपितम् इति समाप्तम् जी स्वामिचरण एकादशे तन्त्रं निरूपितम् जी तन्त्रम् एकादशे निरूपितम् द्वादशे प्रसङ्गः जी अन्यार्थेन अन्यस्य तत्तत्प्रयुक्तिशब्दस्योपकारः प्रसङ्गः यथा भोजनार्थं प्रथम आगतस्य आचार्यस्य कृतेन सूपा सूपापु किमस्ति सूपापु उपाधि उपक्रियमाण परिचारकादिवत् तदुपजीव्य प्रयोजकम् तन्न प्रसङ्गः प्रासंगिकम् किन्तु आचार्यार्थ कृत सूपादि उपक्रियमाणः आचार्याणां कृते सूपादि निर्मातॄणाम् येषां सविशेषणानाम् उपक्रियमाण परिचारकादिवत् तदुपजीव्य प्रयोजकम् तो परिचारकाणां तत् जीविकार्थं भवति तदुपजीव्य प्रयोजकम् परिचारकाणां कृते अपि भवति जी यथा दध्यानयने उपक्रियमाणं वाजिनं पुरोडाशकपालं प्रति तुषोपवापस्य शेषित्वे सति अपि न तत् प्रयुक्तिशक्तिः पुरोडाशकपालिन इति सविशेषणेन उपादानेन अन्यप्रयुक्ति उपजीव्यत्वात् आविष्करणात् स च प्रसङ्गः त्रिविधः अनुष्ठानप्रसङ्गः पदार्थप्रसङ्गः शास्त्रप्रसङ्गः स च प्रसङ्गः त्रिविधः
त्रिविधा अनुष्ठान अनुष्ठानप्रसङ्गः पदार्थ प्रसंग शास्त्र प्रसंगश्चेति। ये भवतां घटियन्त्रे समयः कति जातः? स्वामीचरणः इदानीं सार्धसप्तवादनं भवति स्वामीचरणः। अच्छा, तो एतावता श्वः प्रसङ्गत्रयम् अध्येष्यामः। अनुष्ठानप्रसङ्गः, पदार्थप्रसङ्गः, शास्त्रप्रसङ्गः। जी स्वामीचरण। ओम स्फटिक ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे चिदानंद रूपाय शिवाय परमात्मने। शिवाय परमात्मा। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमात्मा। नारायण।